उपयातानां सुदृशां कुसुमायुध बाणपात विवशानां अभिवांछितं विधातुं कृतमतिरपि ताजगाथ वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिध कुलवधूधर्मं धर्म्यं खलु देवजनं कर्मतुनो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीं येनीदृशः परं दीनाः मामा करुणा सिन्धो परित्यजेति अतिचिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुना तडान्त वीथिषु गोपीजनोत्तरीयैः आपादित संस्तरे न्यषीदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैस्त्वं मङ्गनालोकम् आकुली च कृषे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासा तदपि विभोरसविवश स्वादानं कान्दसुप्रुवाम् अदधाः कन्दलितघर्मलेशं कुन्दमृदुस्मेर वक्त्रपाथोजं नन्दसुतत्वां त्रिजगत्सुन्दरम् उपगुह्य नन्दिता बाला।